ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अथ षष्ठोऽध्यायः। अथ षष्ठोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। अनाश्रितः कर्मफलम्। अनाश्रितः कर्मफलम्। कार्यं कर्म करोति यः। कार्यं कर्म करोति यः। स सन्न्यासी च योगी च। स सन्न्यासी च योगी च। न निरग्निर्न चाक्रियः। न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्। यं सन्न्यासमिति प्राहुर्। योगन्तं विद्धि पाण्डव। योगन्तं विद्धि पाण्डव। नैह्यसन्न्यस्तसङ्कल्पो। नैह्यसन्न्यस्तसङ्कल्पो। योगी भवति कश्चन। योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं। आरुरुक्षोर्मुनेर्योगं। कर्म कारणमुच्यते। कर्म कारणमुच्यते। योगारूढस्य तस्यैव। योगारूढस्य तस्यैव। शमः कारणमुच्यते। शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु। यदा हिनेन्द्रियार्थेषु। न कर्मस्वनुषज्जते। न कर्मस्वनुषज्जते। सर्वसङ्कल्पसन्न्यासी। सर्वसङ्कल्पसन्न्यासी। योगारूढस्तदोच्यते। योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानम्। उद्धरेदात्मनात्मानम्। नात्मानमवसादयेत्। नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुर्। आत्मैव ह्यात्मनो बन्धुर्। आत्मैव रिपुरात्मनः। आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य। बन्धुरात्मात्मनस्तस्य। येनात्मैवात्मना जितः। येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे। अनात्मनस्तु शत्रुत्वे। वर्तेतात्मैव शत्रुवत्। वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य। जितात्मनः प्रशान्तस्य। परमात्मा समाहितः। परमात्मा समाहितः। शीतोष्णसुखदुःखेषु। शीतोष्णसुखदुःखेषु। तथा मानापमानयोः। तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा। ज्ञानविज्ञानतृप्तात्मा। कूटस्थो विजितेन्द्रियः। कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी। युक्त इत्युच्यते योगी। समलोष्टाश्मकाञ्चनः। समलोष्टाश्मकाञ्चनः। सुहृन्मित्रार्युदासीन। सुहृन्मित्रार्युदासीन। मध्यस्थद्वेष्यबन्धुषु। मध्यस्थद्वेष्यबन्धुषु। साधुष्वपि च पापेषु। साधुष्वपि च पापेषु। समबुद्धिर्विशिष्यते। समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम्। योगी युञ्जीत सततम्। आत्मानं रहसि स्थितः। आत्मानं रहसि स्थितः। एकाकीयत चित्तात्मा। एकाकीयत चित्तात्मा। निराशीरपरिग्रहः। निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य। शुचौ देशे प्रतिष्ठाप्य। स्थिरमासनमात्मनः। स्थिरमासनमात्मनः। नात्युच्छ्रितं नातिनीचै। नात्युच्छ्रितं नातिनीचै। चैलाजिनकुशोत्तरम्। चैलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा। तत्रैकाग्रं मनः कृत्वा। यतचित्तेन्द्रियक्रियः। यतचित्तेन्द्रियक्रियः। उपविश्यासने युञ्ज्यात्। उपविश्यासने युञ्ज्यात्। योगमात्मविशुद्धये। योगमात्मविशुद्धये। समं कायशिरोग्रीवन्। समं कायशिरोग्रीवन्। धारयन्नचलं स्थिरः। धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वन्। सम्प्रेक्ष्य नासिकाग्रं स्वन्। दिशश्चानवलोकयन्। दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभीर्। प्रशान्तात्मा विगतभीर्। ब्रह्मचारिव्रते स्थितः। ब्रह्मचारिव्रते स्थितः। मनः संयम्यमच्चित्तो। मनः संयम्यमच्चित्तो। युक्त आसीत मत्परः। युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानै। युञ्जन्नेवं सदात्मानै। योगी नियतमानसः। योगी नियतमानसः। शान्तिं निर्वाणपरमां। शान्तिं निर्वाणपरमां। मत्संस्थामधिगच्छति। मत्संस्थामधिगच्छति। नात्यश्नतस्तु योगोऽस्ति। नात्यश्नतस्तु योगोऽस्ति। न चैकान्तमनश्नतः। न चैकान्तमनश्नतः। न चातिस्वप्नशीलस्य। न चातिस्वप्नशीलस्य। जाग्रतो नैव चार्जुन। जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य। युक्ताहारविहारस्य। युक्तचेष्टस्य कर्मसु। युक्तचेष्टस्य कर्मसु। युक्तस्वप्नावबोधस्य। युक्तस्वप्नावबोधस्य। योगो भवति दुःखः। योगो भवति दुःखः। यदा विनियतं चित्तम्। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते। आत्मन्येवावतिष्ठते। निःस्पृहः सर्वकामेभ्यो। निःस्पृहः सर्वकामेभ्यो। युक्त इत्युच्यते तदा। युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो। यथा दीपो निवातस्थो। नेङ्गते सोपमा स्मृता। नेङ्गते सोपमा स्मृता। योगिनो यतचित्तस्य। योगिनो यतचित्तस्य। युञ्जतो योगमात्मनः। युञ्जतो योगमात्मनः। यत्रो परमते चित्तम्। यत्रो परमते चित्तम्। निरुद्धं योगसेवया। निरुद्धं योगसेवया। यत्र चैवात्मनात्मानम्। यत्र चैवात्मनात्मानम्। पश्यन्नात्मनि तुष्यति। पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यत्तद्। सुखमात्यन्तिकं यत्तद्। बुद्धिग्राह्यमतीन्द्रियम्। बुद्धिग्राह्यमतीन्द्रियम्। वेत्ति यत्र न चैवायम्। वेत्ति यत्र न चैवायम्। स्थितश्चलति तत्त्वतः। स्थितश्चलति तत्त्वतः। यल्लब्ध्वा चापरल्लाभम्। यल्लब्ध्वा चापरल्लाभम्। मन्यते नाधिकं ततः। मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन। यस्मिन् स्थितो न दुःखेन। गुरुणापि विचाल्यते। गुरुणापि विचाल्यते। तं विद्यात् दुःखसंयोग। तं विद्यात् दुःखसंयोग। वियोगं योगसंज्ञितम्। वियोगं योगसंज्ञितम्। स निश्चयेन योक्तव्यो। स निश्चयेन योक्तव्यो। योगो निर्विण्णचेतसा। योगो निर्विण्णचेतसा। सङ्कल्पप्रभवान् कामांस्। सङ्कल्पप्रभवान् कामांस्। त्यक्त्वा सर्वानशेषतः। त्यक्त्वा सर्वानशेषतः। मनसैवेन्द्रियग्रामौ। मनसैवेन्द्रियग्रामौ। विनियम्य समन्ततः। विनियम्य समन्ततः। शनैः शनैरुपरमेत्। शनैः शनैरुपरमेत्। बुद्ध्या धृतिगृहीतया। बुद्ध्या धृतिगृहीतया। आत्मसंस्थं मनः कृत्वा। आत्मसंस्थं मनः कृत्वा। न किञ्चिदपि चिन्तयेत्। न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति। यतो यतो निश्चरति। मनश्चैचलमस्थिरम्। मनश्चैचलमस्थिरम्। ततस्ततो नियम्यैतद्। ततस्ततो नियम्यैतद्। आत्मन्येव वशन्नयेत्। आत्मन्येव वशन्नयेत्। प्रशान्तमनसं ह्येनै। प्रशान्तमनसं ह्येनै। योगिनं सुखमुत्तमम्। योगिनं सुखमुत्तमम्। उपैति शान्तरजसम्। उपैति शान्तरजसम्। ब्रह्मभूतमकल्मषम्। ब्रह्मभूतमकल्मषम्। युञ्जन्नेवं सदात्मानै। युञ्जन्नेवं सदात्मानै। योगी विगतकल्मषः। योगी विगतकल्मषः। सुखेन ब्रह्म संस्पर्शम्। सुखेन ब्रह्म संस्पर्शम्। अत्यन्तं सुखमश्नुते। अत्यन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं। सर्वभूतस्थमात्मानं। सर्वभूतानि चात्मनि। सर्वभूतानि चात्मनि। ईक्षते योगयुक्तात्मा। ईक्षते योगयुक्तात्मा। सर्वत्र समदर्शनः। सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र। यो मां पश्यति सर्वत्र। सर्वं च मयि पश्यति। सर्वं च मयि पश्यति। तस्याहं न प्रणश्यामि। तस्याहं न प्रणश्यामि। स च मे न प्रणश्यति। स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां। सर्वभूतस्थितं यो मां। भजत्येकत्वमास्थितः। भजत्येकत्वमास्थितः। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। स योगी मयि वर्तते। स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र। आत्मौपम्येन सर्वत्र। समं पश्यति योऽर्जुन। समं पश्यति योऽर्जुन। सुखं वा यदि वा दुःखं। सुखं वा यदि वा दुःखं। स योगी परमो मतः। स योगी परमो मतः। अर्जुन उवाच। अर्जुन उवाच। योऽयं योगस्त्वया प्रोक्तस्। योऽयं योगस्त्वया प्रोक्तस्। साम्येन मधुसूदन। साम्येन मधुसूदन। एतस्याहं न पश्यामि। एतस्याहं न पश्यामि। चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण। चञ्चलं हि मनः कृष्ण। प्रमाथि बलवदृढम्। प्रमाथि बलवदृढम्। तस्याहं निग्रहं मन्ये। तस्याहं निग्रहं मन्ये। वायोरिव सुदुष्करम्। वायोरिव सुदुष्करम्। श्रीभगवानुवाच। श्रीभगवानुवाच। असंशयं महाबाहो। असंशयं महाबाहो। मनो दुर्निग्रहं चलम्। मनो दुर्निग्रहं चलम्। अभ्यासेन तु कौन्तेय। अभ्यासेन तु कौन्तेय। वैराग्येण च गृह्यते। वैराग्येण च गृह्यते। असंयतात्मना योगो। असंयतात्मना योगो। दुष्प्राप इति मे मतिः। दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता। वश्यात्मना तु यतता। शक्यो वाप्तुमुपायतः। शक्यो वाप्तुमुपायतः। यतः। अर्जुन उवाच। अर्जुन उवाच। अयति श्रद्धयोपेतो। अयति श्रद्धयोपेतो। योगाच्चलितमानसः। योगाच्चलितमानसः। अप्राप्य योगसंसिद्धिं। अप्राप्य योगसंसिद्धिं। कां गतिं कृष्ण गच्छति। कां गतिं कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टश्। कच्चिन्नो भयविभ्रष्टश्। छिन्नाभ्रमिव नश्यति। छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो। अप्रतिष्ठो महाबाहो। विमूढो ब्रह्मणः पथि। विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण। एतन्मे संशयं कृष्ण। छेत्तुमर्हस्य शेषतः। छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य। त्वदन्यः संशयस्यास्य। छेत्ता नैह्युपपद्यते। छेत्ता नैह्युपपद्यते। श्रीभगवानुवाच। श्रीभगवानुवाच। पार्थ नैवेह नामुत्र। पार्थ नैवेह नामुत्र। विनाशस्तस्य विद्यते। विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित्। न हि कल्याणकृत् कश्चित्। दुर्गतिं तात गच्छति। दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतान् लोकान्। प्राप्य पुण्यकृतान् लोकान्। उषित्वा शाश्वतीः समाः। उषित्वा शाश्वतीः समाः। शुचीनां श्रीमतां गेहे। शुचीनां श्रीमतां गेहे। योगभ्रष्टोऽभिजायते। योगभ्रष्टोऽभिजायते। अथवा योगिनामेव। अथवा योगिनामेव। कुले भवति धीमताम्। कुले भवति धीमताम्। एतद्धि दुर्लभतरम्। एतद्धि दुर्लभतरम्। लोके जन्म यदीदृशम्। लोके जन्म यदीदृशम्। तत्र तं बुद्धिसंयोगम्। तत्र तं बुद्धिसंयोगम्। लभते पौर्वदेहिकम्। लभते पौर्वदेहिकम्। यतते च ततो भूयस्। यतते च ततो भूयस्। संसिद्धौ कुरु नन्दन। संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव। पूर्वाभ्यासेन तेनैव। ह्रियते ह्यवशोऽपि सः। ह्रियते ह्यवशोऽपि सः। जिज्ञासुरपि योगस्य। जिज्ञासुरपि योगस्य। शब्दब्रह्मातिवर्तते। शब्दब्रह्मातिवर्तते। प्रयत्नाद्यतमानस्तु। प्रयत्नाद्यतमानस्तु। योगी संशुद्ध किल्बिषः। योगी संशुद्ध किल्बिषः। अनेकजन्म संसिद्धस्। अनेकजन्म संसिद्धस्। ततो याति परां गतिम्। ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी। तपस्विभ्योऽधिको योगी। ज्ञानिभ्योऽपि मतोऽधिकः। ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी। कर्मिभ्यश्चाधिको योगी। तस्माद्योगी भवार्जुन। तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषां। योगिनामपि सर्वेषां। मद्गतेनान्तरात्मना। मद्गतेनान्तरात्मना। श्रद्धावान् भजते यो माम्। श्रद्धावान् भजते यो माम्। स मे युक्ततमो मतः। स मे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु। ॐ तत्सदिति श्रीमद्भगवद्गीतासु। उपनिषत्सु ब्रह्मविद्यायां। उपनिषत्सु ब्रह्मविद्यायां। योगशास्त्रे श्रीकृष्णार्जुनसंवादे। योगशास्त्रे श्रीकृष्णार्जुनसंवादे। आत्मसंयमयोगो नाम। आत्मसंयमयोगो नाम। षष्ठोऽध्यायः। षष्ठोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णार्पणमस्तु। हरये नमः। हरये नमः। हरये नमः। हरये नमः। हरये नमः। हरये नमः।